शाम्भवीं रभलावर्ण उमा पार्वती कालीं भैरवनीं नमो। कात्यायनी भैरवीं नमो ते नवदुर्गाय भद्रकाली नमामहम् अम्बिका परमेश्वर्यम्। सर्वदारिद्र्यविनाशनं दुःखरोगविनाशं च भद्रकाली नमामहम् अम्बिका परमेश्वर्यं सर्वकार्यविजयी भवाम्। सर्वमहिषसुरमर्दिनीं दुष्टासुरसंहारिणीं पापासुरनाशिनीं सकल अधर्मविनाशिनीं कालिनी कालित्ररूपिणीं घोरसंहारणीं श्रीमगा। देवदेवातिदेवकुलत्रिपुरसुन्दरी जगज्जननी आदिपराशक्तिम् अखिलाण्डकोटि श्रीब्रह्माण्डनायकी ब्रह्ममण्डलवासिनि ब्रह्मलोकपालिनि ब्रह्माम्बिकाय देवी मघा कार्तिकेय माताय श्रीमात्मघा जगदम्बा जयदुर्गा श्रीमती महा दिव्यवडिवाम्बिका देवीं परिपूरणनामाशीर्वादेन अरुषा नाम दुहितृभ्यां च तुलालग्नार्दनमिवस्याहां नक्षत्र जन्मोद्गत जीवात्मस्याहां नित्यमानहं धनं देहीं धान्यं देहीं भवं देहीं भवयोगितानं देहीं पशुं देहीं पशुपुत्रणं देहीं ॐ अष्टं ऐश्वर्यानं देहीं श्रियालाभानं मङ्गललाभानं विजयलाभानं वीर्यलाभानम् आदित्यलाभानं सकल सत्श्रीख सौभाग्यलाभानं सकल व्यापारकेन्द्रलाभ सहस्यां सहस्य चित्तसन्तानस्यं सकल प्रार्थन कार्य विजयी भवान श्री अखिलाण्डकोटि ब्रह्माण्डनायकी नमो ब्रह्ममण्डलेश्वरलोकार्थचारिणी महाभद्रकाली आदिपराशक्ति अम्बाल् परमेश्वरीं साधयन्तु नमो नमः। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिमृध्यानगन्ध्यं वन्दे श्रीविष्णुं भोभयहरं सर्वलोकैकनाथं श्रियाकान्ताय कल्याणनिधये निधये भवनेत्रिणः श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाम्यचनों हरि नमस्ते विष्णु वल्लभाय गोविन्दाय नारायणाय हरिहराय सकल परमात्माय जीवात्माय श्रीमाद्महाविष्णु वैश्रवण गोविन्द नारायण वेङ्कटेश्वर तिरुपति तिरुमलस्वामीं सकल मत्स्यः वामन कूर्म नृसिंह परशुराम श्रीराम श्रीकृष्ण श्रीबुद्ध श्रीकल्की என்றக दशावतारस्वरूपाय मघ विष्णु वैश्रवण गोविन्द नारायण देवतां स्वामिं प्रधान तिरुपति तिरुमल श्रीमगा वैश्रवण पत्नी मघालक्ष्मी देवी अम्बिकाय श्रीधनलक्ष्मीं धान्यलक्ष्मीं गजलक्ष्मीं ह्रियलक्ष्मीं सन्तानलक्ष्मीं आदित्यलक्ष्मीं सकलधैर्य विजय वेट्रीलक्ष्मी देवतावि अम्बिका परमेश्वरी प्रधान मगा विष्णु लक्ष्मी दिव्य देवतस्याहां दिव्यानुग्रहेण अरुषा नाम दुहितृभ्यां च तुलालग्नार्तनमिवस्याहां जन्मोद्गतः जन्मलग्नस्याहां सकल प्रार्थन कार्य विजय वीर्य वेट्री पेरुवायाग श्रीमात् महाविष्णु वैश्रवण गोविन्द नारायण देवता महालक्ष्मी देवतावीं दिव्यमान आशीर्वादयनं देहिं देहिं स्वाहा। ॐ कन्धाय कडम्भाय कुमराय मुरुगाय सरवणभवाय वीरातिवीराय देवातिदेवाय देवसेनापताय महाराजाधिराजाय राजमार्ताण्डाय राजगम्भीरराजकुलतिलक ईलेण्ड पदिनाङ्गलोकतिन्नधिपति मघा कन्दस्वामी देवतां प्रधान सकल श्रीदेवयानी श्रीमतीं श्री इन्द्रदुहितृणी माताय श्रीमहां लङ्काकुलतिलकसुन्दरी महावल्ली परमेश्वरीम् अम्बिकाय प्रदानस्याहां सकलमैल्वाघनरूपाय वेट्रिवेलायुधधारणाय कन्धाय कडम्भाय कुमराय मुरुघाय सरवणभवाय श्रीमात्मगास्कन्दकुमारदेवतां प्रधानवल्ली देवयानी माताम् अरुषानामिकायः तुलालग्नार्तनमिवस्याहां जन्मोद्गतपुत्रीभ्यां च। नित्यमानं धनं देहि धान्यं देहि भवं देहि भवयोगितानहं देहि पशुं देहि पशुपुत्रणं देहि अष्टं देहि ऐश्वर्यं देहि श्रियालाभानं देहि मङ्गललाभानं देहि विजयलाभानं देहि वीर्यलाभानं देहि सकलसौभाग्य लाभानं देहि देहि नमो नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो महा गणपतिं प्रचोदयात्।